विश्वनादाष्टकं गङ्गातरङ्गकमनीयजटाकलापं गौरीनिरन्तरविभूषित वामभागं नारायणप्रियमनङ्गमदापहारं वाराणसी पुरपतिं भज विश्वनादं वाचामगोचरमनेकगुणस्वरूपम् वागीशविष्णुसुरसेवितपादपीठं वामेन विग्रहवरेण कलत्रवन्तं वाराणसी पुरपतिं भज विश्वनादं भूतादिपं भुजगभूषणभूषिताङ्गं व्याघ्राजिनाम्बरदरं जटिलं त्रिनेत्रं पाशाङ्कुशाभयवरप्रदशूलपानिम् वाराणसीपुरपतिं भज विश्वनादं शीतां शुशोभितकिरीटविराजमानं पालेक्षनानलविशोषितपञ्चबानं नागादिपारचितबासुरकर्णपुरं वाराणसीपुरपतिं भज विश्वनाथं पञ्चाननं दुरितमत्तमतङ्गजानाम् नागान्तकं धनुजपुङ्गवपन्नगानां दावानलं मरणशोकजराटवीणां वाराणसीपुरपतिं भज विश्वनादं तेजोमयं सुगुणनिर्गुणमद्वितीयम् आनन्दकन्दमपराजितमप्रमेयं नागात्मकं सकलनिष्कलमात्मरूपम् वाराणसी पुनपतिं भज विश्वनाथं रागादिदोषरहितस्वजनानुरागं वैराग्यशान्तिनिलयं गिरिजासहायं माधुर्यधैर्यसुभगं गरलाभिरामं वाराणसी पुरपतिं भज विश्वनादम् आशां विहाय परिहृत्य परस्य निन्दाम् पापे च सुनिवार्य मनःसमाधौ आदाय हृत्कमलमध्यगतं प्ररेशं वाराणसी पुरपतिं भज विश्वनाथं वाराणसी पुरपतिस्तवनं शिवस्य व्याख्यातमष्टकमिदं मनुष्या विद्यां श्रियं विपुलसौख्यमनन्तकीर्तिम् सम्प्राप्य देहविलये लभते च मोक्षं विश्वनादाष्टकमिदं यः पटे शिवसन्निधौ शिवलोकमवाप्नोति शिवेना सह मोदते इति श्रीव्यासमहर्षिप्रणेतां श्रीविश्वनादाष्टकं सम्पूर्णम्